प्रधानमंत्री श्री नरेंद्र मोदी चीन राष्ट्रपति जिनपिंग महोदयेन च नव इतिहास विरचित। मामल्लपुरम नगरे द्वितीय अनौपचारिक शिखर सम्मेलन समारब्धम्। प्रधानमंत्री श्री मोदी चीन राष्ट्रपति श्री जिनपिंग च स्वीकृतवन्तौ यद् आतंकवादः अतिवादश्च उभयनिष्ठं संकटं वर्तते। विदेश मंत्रालयो भनति यद् व्यापार विकासयोः विषयौ परिचर्चितौ। उपराष्ट्रपति श्री एम वेंकैया नायडू कॉमरोस राष्ट्रपतिना प्रतिनिधिमंडल स्तरीय संभाषणम् अनुष्ठितवान्। षट् सन्धयः हस्ताक्षरिताः, तेन तत्रत्या संसदपि संबोधिता। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर हर्षवर्धनः निर्मलतायाः उच्चं मानदंडं संधारितुं केन्द्रीय स्वास्थ्य संस्थाभ्यः चिकित्सालयेभ्यश्च कायाकल्प पारितोषिकानि प्रादात्। पुणे नगरे दक्षिण आफ्रिका देशं विरुद्ध भारतस्य स्थितिः दृढतरा। भारतेन षट् शताधिकान् धावनांकान् उपार्ज्य प्रथम सत्रियं क्रीडावसानम् उद्घोषितम्। अभिवादिगे, अहमस्मि चंद्रभूषण झा। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ विस्तरेण वार्ताः। तमिलनाडु प्रान्तस्य मामल्लपुरम नाम्नि समुद्र तटवर्तिनि नगरे शुक्रवासरे प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः अथ च चीन राष्ट्रपतेः श्री जिनपिंग महोदयस्य मध्ये ऐतिहासिकं द्वितीयं अनौपचारिकं सम्भाषणं समारब्धम्। जगतः द्वयोः प्राच्य सभ्यतयोः नेत्रोर्मीलनेन पुराकालिकेषु सौहार्द्रमय सम्बन्धेषु पुनर्नवत्वम् आपादितम्। नेत्रद्वयस्य सम्भाषणेन आयत्यामपि पारस्परिकः सहयोगः अभिनवां दिशं स्प्रक्ष्यति। श्रीमोदी अथ च श्रीजिनपिङ्गः तृतीयपाण्डवस्य अर्जुनस्य तपःशिलातलं निरैक्षताम्। द्वावपि नेतारौ पञ्चपाण्डवेभ्यः तदीयभार्यायै पाञ्चाल्यै च समर्पितान् पञ्चरथान् अपि दृष्टवन्तौ। तदनु उभाभ्यां पयोधितटे अवस्थितं दक्षिणभारतस्य प्राचीनतमेषु मन्दिरेषु अन्यतमं मन्दिरम् अवलोकितम्। अस्मिन् मन्दिरे भगवन्तः शिवः, विष्णुः, मुरुगनः अथ च शक्तिस्वरूपा देवी सहैव विराजन्ते। भारतस्य द्विदिवसीय यात्रार्थं चीन राष्ट्रपतिः श्री शी जिनपिङ्गः यदा गतदिने चेन्नई नगरे विमानपत्तने अवातरत्, तदा तदीय स्वागत समारंभे विशिष्टा सांस्कृतिकी आभा अक्षिलक्षी भूता। अवधेयम् अस्ति यत् इतः पूर्वमपि श्री मोदिनः चीन यात्रा प्रसंगे अथ च श्री जिनपिङ्गस्य भारत यात्रा प्रसंगे सांस्कृतिकानि दृश्यानि नयनातिथि भूतानि। सत्यमेतद् यद् द्वयोरपि देशयोः परम्परायां संयुक्तो रिक्थः विराजते। अस्मादेव हेतोः द्वाभ्यामपि राष्ट्राभ्यां प्रशस्या अतिथिसेवा प्रस्तुता। राष्ट्रपतिः श्री शी जिनपिङ्गः प्रधानमन्त्री नरेन्द्र मोदी चैकं सांस्कृतिकं कार्यक्रमम् अपि निरैक्षताम्। अस्मिन् कार्यक्रमे देशस्य नैकेषां प्रदेशानां लोकप्रचलिताः नृत्यकलाः आभ्यन्तरीकृताः। वैविध्यमयी एषा प्रस्तुतिः भारतीयसंस्कृतेः तत्स्वरूपं प्रादर्शयत् यद्धि क्षितिजे वितो मयूखः इव परः शताब्देभ्यः विराजते। विदेश मंत्रालयेन वार्ताहर सम्मेलनम् एकं कृत्वा शिखरोपवेशन विषये विवरणं प्रदत्तम्। विदेश सचिवेन विजय गोखले वर्येण प्रत्यपादि यत् प्रधानमंत्री श्री नरेन्द्र मोदी चीन राष्ट्रपति शी जिनपिङ्गश्च अभिस्वीकृतवन्तौ यदातंकवादः अतिवादश्च उभयनिष्ठं संकटं वर्तते। अमुनोदितं यद् उभयोः नेत्रयोः मध्ये वाणिज्य विकास विषयेष्वपि मन्त्रणा अभूत्। There was some discussion on trade related issues, on economic issues, on trying to identify areas for investment that the two countries could to encourage.
and also on how to enhance the trade volume and the trade value. Radicalization was a matter of concern to both, and that both would work together to see that radicalization and terrorism did not affect the fabric of our multicultural, multi-ethnic, multi-religious societies. And there was a general sense that both leaders had that this was a common challenge that we face and that we will work together to overcome it. Uparashtrapati M. Venkaiya Naidu Comoros Desasya Yatrayam Vartate. Uparashtrapatina Shukravasare Comoros Sansat Sambodhita.